ರಾಮಾಯಣದಲ್ಲಿ ಸುಂದರ ಕಾಂಡ ಅನ್ನೋದು ಅತ್ಯಂತ ಆಗಿದೆ ಅಂದರೆ ಈ ಸುಂದರ ಕಾಂಡವನ್ನು ಮನೆಯಲ್ಲಿ ಪ್ರತಿದಿನ ಓದ್ತಾ ಇದ್ದರೆ ಅಷ್ಟೈಶ್ವರ್ಯಗಳ ಕೊರತೆ ಇರೋದಿಲ್ಲ ಲಕ್ಷ್ಮಿಯ ಕೃಪಾ ಕಟಾಕ್ಷ ಸಿಗುತ್ತೆ ಮನೆಯಲ್ಲಿ ಶಾಂತಿ ನೆಮ್ಮದಿ ಸಿಗುತ್ತೆ ಈ ರೀತಿ ಬಹಳಷ್ಟು ಹೇಳಲಾಗತ್ತೆ ಈ ಸುಂದರಕಾಂಡ ಏಕಶ್ಲೋಕಿ ಸುಂದರಕಾಂಡ ಅಂತ ಬಹಳ ಚಿಕ್ಕ ಸುಂದರಕಾಂಡ ಇರುತ್ತೆ ಅದರ ಜೊತೆಯಲ್ಲಿ ಸಂಕ್ಷೇಪ ಸುಂದರಕಾಂಡ ಅಂತಿರುತ್ತೆ ಮತ್ತು ವಿವರಣೆಯುಳ್ಳ ದೊಡ್ಡದಾದ ಸುಂದರಕಾಂಡ ಕೂಡ ಇರುತ್ತೆ ಅದರ ಜೊತೆಯಲ್ಲಿ ಭಾಷ್ಯ ಹೇಳುವಂಥದ್ದು ಅರ್ಥ ಹೇಳುವಂಥದ್ದು ಈ ರೀತಿ ಹಲವಾರು ಬಗೆ ಬಗೆಯಲ್ಲಿ ಸುಂದರಕಾಂಡದ ಬಗ್ಗೆ ಹೇಳಲಾಗುತ್ತೆ ಆದರೆ ನಾವು ಮನೆಯಲ್ಲಿ ಪಾರಾಯಣ ಮಾಡಬೇಕು ಏನಾದರೂ ಸಂಕಲ್ಪ ಮಾಡಿಕೊಂಡಿದ್ದೀವಿ ಅದು ನೆರವೇರಬೇಕು ಅಂತ ಇದ್ದಾಗ ಈ ರೀತಿಯ ಸಂಕ್ಷೇಪ ಸುಂದರ ಕಾಂಡವನ್ನು ಪ್ರತಿದಿನ ದಿನ ಹೇಳಿಕೊಂಡ್ರೆ ಆಯಿತು ಹೇಗೆ ನಾವು ಅದನ್ನು ಸಂಕಲ್ಪ ಮಾಡಬೇಕು ಅಂತಂದರೆ ನಮಗೆ ಏನು ಕೋರಿಕೆ ಇದೆಯೋ ಆ ಕೋರಿಕೆಯನ್ನು ಒಂದು ಒಳ್ಳೆಯ ದಿನ ನೋಡಿ ಸಂಕಲ್ಪವನ್ನು ಮಾಡ್ಕೋಬೇಕಾಗತ್ತೆ ಸಂಕಲ್ಪ ಮಾಡಿಕೊಂಡ ನಂತರ ನಾವು ಎಷ್ಟು ದಿನ ಪಾರಾಯಣ ಮಾಡ್ತೀವಿ ಅನ್ನೋದು ಅಂದರೆ ಹನ್ನೊಂದು ದಿನ ಇಪ್ಪತ್ತೊಂದು ನಲವತ್ತೆಂಟು ಈ ರೀತಿ ಕೂಡ ಸಂಕಲ್ಪವನ್ನು ಮಾಡ್ಕೋಬೇಕು ಅದರಂತೆ ಪ್ರತಿ ದಿನ ಹೇಳ್ಕೋಬೇಕು ಅಥವಾ ಶ್ರವಣ ಮಾಡಿಕೊಂಡ್ರೆ ಆಯಿತು ಇದಾದ ನಂತರದಲ್ಲಿ ನಾವು ಎಷ್ಟು ದಿನ ಅಂದ್ಕೊಂಡಿದ್ದೀವಿ ಅಷ್ಟು ದಿನ ಮುಗಿಸಿದ ನಂತರ ಆಂಜನೇಯನಿಗೆ ವಿಶೇಷವಾಗಿ ಪೂಜೆ ಷೋಡಶೋಪಚಾರ ಪೂಜೆ ನೈವೇದ್ಯ ಇತ್ಯಾದಿಯನ್ನು ಮಾಡಿ ನಮ್ಮ ಸುಂದರಕಾಂಡದ ಪಾರಾಯಣವನ್ನು ಮುಗಿಸ್ಬೇಕಾಗತ್ತೆ ಇಲ್ಲ ನಮಗೇನು ಆಸೆಗಳಿಲ್ಲ ಸುಮ್ಮನೆ ಹೇಳ್ಕೊಳ್ತೀವಿ ಅಂದರೆ ಪ್ರತಿ ಮಂಗಳವಾರ ಸುಂದರಕಾಂಡ ಪಾರಾಯಣ ಮಾಡಿದ್ರೆ ಬಹಳ ಒಳ್ಳೆಯದು ಈಗ ಶ್ರೀ ಸಂಕ್ಷೇಪ ಸುಂದರಕಾಂಡವನ್ನು ಶ್ರವಣ ಮಾಡೋಣ ತಥೋ ರಾವಣ ಸೀತಾಯ ಶತ್ರು पदमन्वेष्टुं चारणाचरिते पथि यथा राघवनिर्मुक्तः शरश्वसनविक्रमः तद्वगमिष्यामि लङ्कां रावणपालिताम् प्रविश्य नगरीं लङ्कां कपिराजहितङ्करः छक्रेतपादं सव्यं च शत्रूणां स तु मूर्धनी दृष्टमन्तः पुरं सर्वं दृष्टा रावणयोषितः न सीता दृश्यते साध्वी वृता जातो मम श्रमः प्रविशन्निष्पतञ्चापि प्रपतन्नुपतन्नपि सर्वम अप्यवकाशं च सविचारमहाकविः अशोकवनिता चेयं दृश्यते या महाद्रुमा इमामभिगमिष्यामि न हियं अशोकवनिकायां तु तस्यां वानरपुङ्गवः ततो मलिनसंवितां राक्षसीभिः समावृताम् उपवासकृशां दीनाम् निःश्वसन्तीं पुनः पुनः ददर्शुक्लपक्षादौ चन्द्ररेखामि वामलां तां समीक्ष्य विशालाक्षीम् अधिकं मलिनां कृशां कारणैरुपपादिभिः अस्य देव्या मनस्तस्मिन् तस्य चास्यां प्रतिष्ठितं तेनेयं स च धर्मात्मा मुहूर्तमपि जीवति एवं सीतां तदा दृष्ट्वा हृष्टः पवनसम्भवः जगाममनसारामं प्रशशं सच तं प्रभुं राजा दशरथो नाम रतकुञ्जरवाजिमान् तस्य पुत्रः प्रियो ज्येष्ठः तारादिपनिबाननः रामो नाम विशेषज्ञः श्रेष्ठः सर्वदनुष्मताम् तस्य सत्याभिसन्धस्य वृद्धस्य वचनात्पितुः सभार्यः सह च भ्रात्रा वीरः प्रव्राजितो वनम् ततस्त्वमर्षापहृत जानकी रावणेन तु समार्गमाणास्तां देवीं रामसीतामनिन्दिताम् मित्रं सुग्रीवं नाम वानरम् सुग्रीवेणापि सन्दिष्ट हरयः कामरूपिणः दिक्षु सर्वासुतां देवीं विचिन्वन्ति सहस्रशः तस्य हेतोर्विशालक्ष्याः सागरं वेगवान् प्लुतः यथा रूपां यथा वर्णां यथा लक्ष्मीं च निश्चिताम् अश्रौषं राघवस्याहं सेयमासादिता जानकी चापि तच्छ्रुत्वा विस्मयं परमं गता साद ददर्शकपिं तत्र प्रश्रितं प्रियवादिनम् तामब्रह्मीन्महाते च हनुमान् मारुतात्मजः अहं रामस्य सन्देशात् देवी दूतस्तवागतः वैदेही कुशली रामः त्वां च कौशलमब्रवीत् लक्ष्मणश्च महाते च ब्रतुस्तेऽनुचरप्रियः सातयोः कुशलं देवी निशम्य नरसिंहयोः प्रीतिसंहृष्ट सर्वाङ्गी हनुमन्तम् अथा ब्रवीत् कल्याणी बतगाथेयं लौकिकी प्रतिभाति मे येति जीवन्तमानन्दो नरं वर्षशतादपि भूय एव महाते च हनुमान् मारुतात्मजः प्रश्रितं वाक्यं सीता रामनामाङ्कितं रामनामांकितं पश्य देव्यङ्गुलीयकम् प्रत्ययार्थं तवानीतं तेन दत्तं महात्मना गृहीत्वा प्रेक्षमाणा सा भर्तुः करविभूषणं भर्तारमिव सम्प्राप्तं जानकीमुदिताभवत् ततो वस्त्रगतं मुक्त्वा दिव्यचूडामणिं शुभं प्रदेयो राघवायेति सीता हनुमते ददौ ततस्तु हनुमान् वीरो भभञ्जप्रमदावनम् दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः सरावणसहस्रं मे युद्धे प्रतिबलं भवेत् अर्धयित्वा पुरीं लङ्काम् अभिवाद्य च मैथिलीम् समृद्धार्थो गमिष्यामि मिषतां सर्वरक्षसाम् वेष्टयन्ति स्मलाङ्गुलं जीर्णैः कार्पासकैः पटैः तैलेन परिशिच्याथ ते तत्रावपातयन् दीप्यमाने ततस्तस्य लाङ्गूलाग्रे हनुमतः राक्षसस्ताविक्ष्यः शंसुर्देव्यास्तदप्रियः मङ्गलाभिमुखी तस्य सा तदस्मिन् महाकपेः उपतस्ते विशालाक्षी प्रयताहव्यवाहनं यद्यस्ति पतिशुश्रूषा यद्यस्ति चरितं तपः यदि वास्त्येकपत्नीत्वं शीतो भवहनुमतः हनुमता वेगवता वानरेण महात्मना लङ्कापुरं प्रदग्धं तद्रुद्रेण त्रिपुरं यथा एवमाश्वास्य वैदेहिं देहिं हनुमान् मारुतात्मचः गमनाय मतिं कृत्वा वैदेहीमभ्यवादयत् ततः स कपिशार्दूलः स्वामी सन्दर्शनोत्सुकः आरुरोहगुर्गिरिश्रेष्ठम् अरिष्टमरिमर्दनं निपपातमहेन्द्रस्य शिखरे पादपाकुले दृष्टासीतेति विक्रान्तः संक्षेपणान्यवेदयत् प्रीतिमन्तस्ततः सर्वे वायुपुत्रपुरःपुसराः महेन्द्राग्रं परित्यज्य पुप्लुवः प्लवगर्भशाः निपेतुर्हरिराजस्य समीपे राघवस्य च हनुमांश्च महाबाहुः प्रणम्य शिरसाततः नियतामक्षतां देवीं राघवाय न्यवेदयत् तौ जाताश्वासौ राजपुत्रौ विदित्वा तच्च विज्ञानं राघवाय प्रदाय देव्या चाख्यातं सर्वमेवानुपुर्व्यात् वाचा सम्पूर्णं वायुपुत्रशंस वसिष्ठो वामदेवश्च जाबालिरतकाश्यपः कात्यायनः सुयज्ञश्च गौतमो विजयस्तथा अव्यषिञ्चिन्नरव्याग्रं प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षं वसवो वासवं यथा आयुष्यमारोग्यकरं यशस्व्यं सौभ्यातृत्कं बुद्धिकरं शुभं च श्रोत्रव्यमेतन्नियमेन सद्भिः आख्यानमोजस्करं रुद्धिकामयः एवमेतत्पुरावृत्तम् आख्यानं भद्रमस्तु वः प्रव्याहरतविश्रब्दं बलं विष्णो प्रवर्धताम् लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दि वरश्यामो हृदये सुप्रतिष्ठितः काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः कावेरिवर्धतां काले काले वर्षतु वासवः श्रीरङ्गनाथो जयतु श्रीरङ्ग श्रीश्च वर्दताम स्वस्ति प्रजाभ्य परिपालयन्ताम न्यायेन मार्गेण मही महिषाः गोब्राह्मणेभ्य शुभमस्तु नित्यं लोकासमस्ता सुखिनो भवन्तु मङ्गलं कौसलेन्द्राय महनीयगुणाब्दये चक्रवर्तीतनूजाय सार्वभौमाय मङ्गलं वेदवेदान्तवेद्याय मूर्तये पुंसा मोहनरूपाय पुण्यश्लोकाय मङ्गलम् विश्वामित्रान्तरङ्गाय मिथिलानगरीपते भाग्यानां परिपाकाय भव्यरूपाय मङ्गलं पितृभक्ताय सततं भातृभिसतसीतया नन्दिता किलोकाय रामभद्राय मङ्गलं त्यक् सा चित्रकूटविहारिणे सेव्याय सर्वयमिना धीरोद्धाराय मङ्गलं सौमित्रिणा च जानक्या चापबाणासिधारिणे संसेव्याय सदा भक्त्या स्वामिने मम मङ्गलं दण्डकारण्यवासाय खण्डितामरशत्रवे गृद्रराजाय भक्ताय मुक्तिदायास्तु मङ्गलम् सादरं शबरीदत्त दत्त फलमूलाभिलाषिणे सौलभ्य परिपूर्णाय सत्त्वोद्रिक्ताय मङ्गलम् हनुमत्समवेताय वाली प्रमथनायास्तु महाधीराय मङ्गलं श्रीमते रघुवीराय सेतुल्लङ्घितसिन्धवे जितराक्षसराजाय रणधीराय मङ्गलम् असाध्य नगरीं देव्याम् अभिषिक्ताय सीतय राजादिराजराजाय रामभद्राय मङ्गलम् मङ्गलाशासनपरैः मदाचार्यपुरोगमयी सर्वैश्च पूर्वै पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम् कायेन वाचा मनसैन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते करोमि यद्यत् सकलं परस्म्यै नारायणायेति समर्पयामि नारायणायेति समर्पयामि नारायणायेति समर्पयामि इति श्री ಸಂಕ್ಷೇಪ ಸುಂದರ ಕಾಂಡಂ ಸಂಪೂರ್ಣಂ ರಾಮಾಯಣ ಅಂದ್ರೇ ನಾನಾ ರೀತಿಯಲ್ಲಿ ಇದೆ ಅಂದರೆ ಎಕ್ಸಾಂಪಲ್ ಹೇಳೋದಾದ್ರೆ ತುಳಸಿ ರಾಮಾಯಣ ವಾಲ್ಮೀಕಿ ರಾಮಾಯಣ ಈ ರೀತಿ ಎಷ್ಟೊಂದು ಬಗೆ ಬಗೆಯ ರೀತಿಯಲ್ಲಿ ವಿವರಿಸಲಾಗಿದೆ ಬಣ್ಣಿಸಲಾಗಿದೆ ಅಂಥದ್ರಲ್ಲಿ ಇದು ಒಂದು ಸಂಕ್ಷೇಪ ರಾಮಾಯಣಂ ಅಂತ ಇದನ್ನು ಪ್ರತಿದಿನ ಓದ್ಬೋದು ಮಂಗಳವಾರಗಳಂದು ಓದ್ಬೋದು ಇಲ್ಲ ನಮ್ಮ ಇಷ್ಟಾರ್ಥ ಸಿದ್ಧಿಗಾಗಲಿ ನಾನು ಮೊದಲೇ ತಿಳಿಸಿದ ಹಾಗೆ ಸಂಕಲ್ಪ ಮಾಡಿಕೊಂಡು ಕೂಡ ಓದ್ಕೋಬೋದು ಇದು ಕಷ್ಟ ಓದಲಿಕ್ಕೆ ಅಂತ ಅನಿಸಿದ್ರೆ ಇದನ್ನು ಶ್ರವಣ ಮಾಡಿದ್ರೂ ಕೂಡ ಬಹಳ ಒಳ್ಳೆಯದು ಆಗುತ್ತೆ ಎಲ್ರಿಗೂ ಒಳ್ಳೆಯದಾಗಲಿ ಲೋಕ ಸಮಸ್ತ ಸುಖಿನೋ ಭವಂತು